ॐ श्री गणेशाय नमः। अथ श्री सूर्यस्तोत्र। ॐ सप्ताश्वं समारुह्य अरुणसारथिमुत्तमं श्वेतपद्मधरं देवं त्वां सूर्यं प्रणमाम्यहं। बन्धूकपुष्पसङ्काशं हारकुण्डलभूषणम् एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहं। लोहितस्वर्णसङ्काशं सर्वलोकपितामहं सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहं। त्वं देव ईश्वरः शक्र ब्रह्म विष्णु महेश्वराट् परं धर्मं परं ज्ञानं त्वां सूर्यं प्रणमाम्यहं। त्वं देवलोककर्ता च कीर्त्यात्मा करणांशकं तेजो रुद्रधरं दैवं त्वां सूर्यं प्रणमाम्यहं। पृथिव्यत्तेजो वायुश्च आत्माप्याकाशमेव च सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहं। अखण्डमण्डलाकारं व्याप्तं येन चराचरं गगनालिङ्गमाराध्यं त्वां सूर्यं प्रणमाम्यहं। निर्मलं निर्विकल्पं च निर्विकारं निरामयं जगत्कर्ता जगद्धर्तास्त्वां सूर्यं प्रणमाम्यहं। सूर्यस्तोत्रं जपे नित्यं ग्रहपीडाविनाशनं धनं धान्यं मनोवाञ्छा श्रियः प्राप्नोति नित्यशः। शिवरात्रिसहस्रेषु कृत्वा जागरणं भवेत् यत्फलं लभते सर्वं तद्वै सूर्यस्य दर्शनात्। एकादशी सहस्राणि सङ्क्रान्त्ययुतमेव च सप्तकोटिषु दर्शेषु तत्फलं सूर्यदर्शनात्। अश्वमेधसहस्राणि वाजपेयशतानि च कोटिकन्याप्रदानानि तत्फलं सूर्यदर्शनात्। गयापिण्डः परं दाने पितॄणां च समुद्धरं दृष्ट्वा ह्यग्रेश्वरं देवं तत्फलं समवाप्नुयात्। अग्नेश्वरसमोपेतो सोमनाथस्तथैव च केदारमुदकं पीत्वा पुनर्जन्म न विद्यते। सूर्यस्तोत्रं पठेन्नित्यम् एकचित्तः समाहितः दुःखदारिद्र्यनिर्मुक्तः सूर्यलोकं स गच्छति। श्रीसूर्यदेवार्पणमस्तु। सप्ताश्वं समारुह्य अरुणसारथिमुत्तमं श्वेतपद्मधरं देवं त्वां सूर्यं प्रणमाम्यहं। बन्धूकपुष्पसङ्काशं हारकुण्डलभूषणम् एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहं। लोहितस्वर्णसङ्काशं सर्वलोकपितामहं सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहं। त्वं देव ईश्वरः शक्र ब्रह्म विष्णु महेश्वराट् परं धर्मं परं ज्ञानं त्वां सूर्यं प्रणमाम्यहं। त्वं देवलोककर्ता च कीर्त्यात्मा करणांशकं
तेजो रुद्रधरं दैवं त्वां सूर्यं प्रणमाम्यहं पृथिव्यत्तेजो वायुश्च आत्माप्याकाशमेव च सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहम् अखण्डमण्डलाकारं व्याप्तं येन चराचरं गगनालिङ्गमाराध्यं त्वां सूर्यं प्रणमाम्यहं निर्मलं निर्विकल्पं च निर्विकारं निरामयं जगत्कर्ता जगद्धर्तास्त्वां सूर्यं प्रणमाम्यहं सूर्यस्तोत्रं जपे नित्यं ग्रहपीडाविनाशनं धनं धान्यं मनोवाञ्छा श्रियः प्राप्नोति नित्यशः शिवरात्रिसहस्रेषु कृत्वा जागरणं भवेत् यत्फलं लभते सर्वं तद्वै सूर्यस्य दर्शनात् एकादशी सहस्राणि सङ्क्रान्त्ययुतमेव च सप्तकोटिषु दर्शेषु तत्फलं सूर्यदर्शनात् अश्वमेधसहस्राणि वाजपेयशतानि च कोटिकन्याप्रदानानि तत्फलं सूर्यदर्शनात् गयापिण्डः परं दाने पितॄणां च समुद्धरं दृष्ट्वा ह्यग्रेश्वरं देवं तत्फलं समवाप्नुयात् अग्नेश्वरसमोपेतो सोमनाथस्तथैव च केदारमुदकं पीत्वा पुनर्जन्म न विद्यते सूर्यस्तोत्रं पठेन्नित्यम् एकचित्तः समाहितः दुःखदारिद्र्यनिर्मुक्तः सूर्यलोकं स गच्छति श्रीसूर्यदेवार्पणमस्तु सप्ताश्वं समारुह्य अरुणसारथिमुत्तमं श्वेतपद्मधरं देवं त्वां सूर्यं प्रणमाम्यहं बन्धूकपुष्पसङ्काशं हारकुण्डलभूषणम् एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहं लोहितस्वर्णसङ्काशं सर्वलोकपितामहं सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहं त्वं देव ईश्वरः शक्र ब्रह्म विष्णु महेश्वराट् परं धर्मं परं ज्ञानं त्वां सूर्यं प्रणमाम्यहं त्वं देवलोककर्ता च कीर्त्यात्मा करणांशकं तेजो रुद्रधरं दैवं त्वां सूर्यं प्रणमाम्यहं पृथिव्यत्तेजो वायुश्च आत्माप्याकाशमेव च सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहम् अखण्डमण्डलाकारं व्याप्तं येन चराचरं गगनालिङ्गमाराध्यं त्वां सूर्यं प्रणमाम्यहं निर्मलं निर्विकल्पं च निर्विकारं निरामयं जगत्कर्ता जगद्धर्तास्त्वां सूर्यं प्रणमाम्यहं सूर्यस्तोत्रं जपे नित्यं ग्रहपीडाविनाशनं धनं धान्यं मनोवाञ्छा श्रियः प्राप्नोति नित्यशः शिवरात्रिसहस्रेषु कृत्वा जागरणं भवेत्
यत्फलं लभते सर्वं तद्वै सूर्यस्य दर्शनात्। एकादशी सहस्राणि सङ्क्रान्त्ययुतमेव च सप्तकोटिषु दर्शेषु तत्फलं सूर्यदर्शनात्। अश्वमेधसहस्राणि वाजपेयशतानि च कोटिकन्याप्रदानानि तत्फलं सूर्यदर्शनात्। गयापिण्डः परं दाने पितॄणां च समुद्धरं दृष्ट्वा ह्यग्रेश्वरं देवं तत्फलं समवाप्नुयात्। अग्नेश्वरसमोपेतो सोमनाथस्तथैव च केदारमुदकं पीत्वा पुनर्जन्म न विद्यते। सूर्यस्तोत्रं पठेन्नित्यम् एकचित्तः समाहितः दुःखदारिद्र्यनिर्मुक्तः सूर्यलोकं स गच्छति। श्रीसूर्यदेवार्पणमस्तु। सप्ताश्वं समारुह्य अरुणसारथिमुत्तमं श्वेतपद्मधरं देवं त्वां सूर्यं प्रणमाम्यहम्। बन्धूकपुष्पसङ्काशं हारकुण्डलभूषणम् एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहम्। लोहितस्वर्णसङ्काशं सर्वलोकपितामहं सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहम्। त्वं देव ईश्वरः शक्र ब्रह्मविष्णुमहेश्वराट् परं धर्मं परं ज्ञानं त्वां सूर्यं प्रणमाम्यहम्। त्वं देवलोककर्ता च कीर्त्यात्मा करणांशकं तेजो रुद्रधरं दैवं त्वां सूर्यं प्रणमाम्यहम्। पृथिव्यत्तेजो वायुश्च आत्माप्याकाशमेव च सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं गगनालिङ्गमाराध्यं त्वां सूर्यं प्रणमाम्यहम्। निर्मलं निर्विकल्पं च निर्विकारं निरामयं जगत्कर्ता जगद्धर्तास्त्वां सूर्यं प्रणमाम्यहम्। सूर्यस्तोत्रं जपेन्नित्यं ग्रहपीडाविनाशनं धनं धान्यं मनोवाञ्छा श्रियः प्राप्नोति नित्यशः। शिवरात्रिसहस्रेषु कृत्वा जागरणं भवेत् यत्फलं लभते सर्वं तद्वै सूर्यस्य दर्शनात्। एकादशी सहस्राणि सङ्क्रान्त्ययुतमेव च सप्तकोटिषु दर्शेषु तत्फलं सूर्यदर्शनात्। अश्वमेधसहस्राणि वाजपेयशतानि च कोटिकन्याप्रदानानि तत्फलं सूर्यदर्शनात्। गयापिण्डः परं दाने पितॄणां च समुद्धरं दृष्ट्वा ह्यग्रेश्वरं देवं तत्फलं समवाप्नुयात्। अग्नेश्वरसमोपेतो सोमनाथस्तथैव च केदारमुदकं पीत्वा पुनर्जन्म न विद्यते। सूर्यस्तोत्रं पठेन्नित्यम् एकचित्तः समाहितः दुःखदारिद्र्यनिर्मुक्तः
सूर्यलोकं स गच्छति। श्रीसूर्यदेवार्पणमस्तु। सप्ताश्वं समारुह्य अरुणसारथिमुत्तमं श्वेतपद्मधरं देवं त्वां सूर्यं प्रणमाम्यहं। बन्धूकपुष्पसङ्काशं हारकुण्डलभूषणम् एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहं। लोहितस्वर्णसङ्काशं सर्वलोकपितामहं सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहं। त्वं देव ईश्वरः शक्र ब्रह्म विष्णुमहेश्वराट् परं धर्मं परं ज्ञानं त्वां सूर्यं प्रणमाम्यहं। त्वं देवलोककर्ता च कीर्त्यात्मा करणांशकं तेजो रुद्रधरं दैवं त्वां सूर्यं प्रणमाम्यहं। पृथिव्यत्तेजो वायुश्च आत्माप्याकाशमेव च सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं गगनालिङ्गमाराध्यं त्वां सूर्यं प्रणमाम्यहम्। निर्मलं निर्विकल्पं च निर्विकारं निरामयं जगत्कर्ता जगद्धर्तास्त्वां सूर्यं प्रणमाम्यहम्। सूर्यस्तोत्रं जपे नित्यं ग्रहपीडाविनाशनं धनं धान्यं मनोवाञ्छा श्रियः प्राप्नोति नित्यशः। शिवरात्रिसहस्रेषु कृत्वा जागरणं भवेत् यत्फलं लभते सर्वं तद्वै सूर्यस्य दर्शनात्। एकादशी सहस्राणि सङ्क्रान्त्ययुतमेव च सप्तकोटिषु दर्शेषु तत्फलं सूर्यदर्शनात्। अश्वमेधसहस्राणि वाजपेयशतानि च कोटिकन्याप्रदानानि तत्फलं सूर्यदर्शनात्। गयापिण्डः परं दाने पितॄणां च समुद्धरं दृष्ट्वा ह्यग्रेश्वरं देवं तत्फलं समवाप्नुयात्। अग्नेश्वरसमोपेतो सोमनाथस्तथैव च केदारमुदकं पीत्वा पुनर्जन्म न विद्यते। सूर्यस्तोत्रं पठेन्नित्यं एकचित्तः समाहितः दुःखदारिद्र्यनिर्मुक्तः सूर्यलोकं स गच्छति। श्रीसूर्यदेवार्पणमस्तु। सप्ताश्वं समारुह्य अरुणसारथिमुत्तमं श्वेतपद्मधरं देवं त्वां सूर्यं प्रणमाम्यहं। बन्धूकपुष्पसङ्काशं हारकुण्डलभूषणम् एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहं। लोहितस्वर्णसङ्काशं सर्वलोकपितामहं सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहं। त्वं देव ईश्वरः शक्र ब्रह्म विष्णुमहेश्वराट् परं धर्मं परं ज्ञानं त्वां सूर्यं प्रणमाम्यहं। त्वं देवलोककर्ता च कीर्त्यात्मा करणांशकं तेजो रुद्रधरं दैवं
त्वां सूर्यं प्रणमाम्यहम् पृथिव्यत्तेजो वायुश्च आत्माप्याकाशमेव च सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहम् अखण्डमण्डलाकारं व्याप्तं येन चराचरं गगनालिङ्गमाराध्यं त्वां सूर्यं प्रणमाम्यहम् निर्मलं निर्विकल्पं च निर्विकारं निरामयं जगत्कर्ता जगद्धर्तास्त्वां सूर्यं प्रणमाम्यहम् सूर्यस्तोत्रं जपे नित्यं ग्रहपीडाविनाशनं धनं धान्यं मनोवाञ्छा श्रियः प्राप्नोति नित्यशः शिवरात्रिसहस्रेषु कृत्वा जागरणं भवेत् यत्फलं लभते सर्वं तद्वै सूर्यस्य दर्शनात् एकादशी सहस्राणि सङ्क्रान्त्ययुतमेव च सप्तकोटिषु दर्शेषु तत्फलं सूर्यदर्शनात् अश्वमेधसहस्राणि वाजपेयशतानि च कोटिकन्याप्रदानानि तत्फलं सूर्यदर्शनात् गयापिण्डः परं दाने पितॄणां च समुद्धरं दृष्ट्वा ह्यग्रेश्वरं देवं तत्फलं समवाप्नुयात् अग्नेश्वरसमोपेतो सोमनाथस्तथैव च केदारमुदकं पीत्वा पुनर्जन्म न विद्यते सूर्यस्तोत्रं पठेन्नित्यम् एकचित्तः समाहितः दुःखदारिद्र्यनिर्मुक्तः सूर्यलोकं स गच्छति श्रीसूर्यदेवार्पणमस्तु सप्ताश्वं समारुह्य अरुणसारथिमुत्तमं श्वेतपद्मधरं देवं त्वां सूर्यं प्रणमाम्यहम् बन्धूकपुष्पसङ्काशं हारकुण्डलभूषणम् एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहम् लोहितस्वर्णसङ्काशं सर्वलोकपितामहं सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहम् त्वं देव ईश्वरः शक्र ब्रह्म विष्णु महेश्वराट् परं धर्मं परं ज्ञानं त्वां सूर्यं प्रणमाम्यहम् त्वं देवलोककर्ता च कीर्त्यात्मा करणांशका तेजो रुद्रधरं दैवं त्वां सूर्यं प्रणमाम्यहम् पृथिव्यत्तेजो वायुश्च आत्माप्याकाशमेव च सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहम् अखण्डमण्डलाकारं व्याप्तं येन चराचरं गगनालिङ्गमाराध्यं त्वां सूर्यं प्रणमाम्यहम् निर्मलं निर्विकल्पं च निर्विकारं निरामयं जगत्कर्ता जगद्धर्तास्त्वां सूर्यं प्रणमाम्यहम् सूर्यस्तोत्रं जपे नित्यं ग्रहपीडाविनाशनं धनं धान्यं मनोवाञ्छा श्रियः प्राप्नोति नित्यशः शिवरात्रिसहस्रेषु कृत्वा जागरणं भवेत् यत्फलं लभते सर्वं
तद्वै सूर्यस्य दर्शनात् 11 सहस्राणि सङ्क्रान्त्ययुतमेव च 7 कोटिषु तत्फलं सूर्यदर्शनात् अश्वमेधसहस्राणि वाजपेयशतानि च कोटिकन्याप्रदानानि तत्फलं सूर्यदर्शनात् गयापिण्डः परं दाने पितॄणां च समुद्धरं दृष्ट्वा ह्यग्रेश्वरं देवं तत्फलं समवाप्नुयात् अग्नेश्वरसमोपेतो सोमनाथस्तथैव च केदारमुदकं पीत्वा पुनर्जन्म न विद्यते सूर्यस्तोत्रं पठेन्नित्यम् एकचित्तः समाहितः दुःखदारिद्र्यनिर्मुक्तः सूर्यलोकं स गच्छति श्रीसूर्यदेवार्पणमस्तु। सप्ताश्वं समारुह्य अरुणसारथिमुत्तमं श्वेतपद्मधरं देवं त्वां सूर्यं प्रणमाम्यहं बन्धूकपुष्पसङ्काशं हारकुण्डलभूषणम् एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहं लोहितस्वर्णसङ्काशं सर्वलोकपितामहं सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहं त्वं देव ईश्वरः शक्र ब्रह्मविष्णुमहेश्वराट् परं धर्मं परं ज्ञानं त्वां सूर्यं प्रणमाम्यहं त्वं देवलोककर्ता च कीर्त्यात्मा करणांशकं तेजो रुद्रधरं दैवं त्वां सूर्यं प्रणमाम्यहं पृथिव्यत्तेजो वायुश्च आत्माप्याकाशमेव च सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहम् अखण्डमण्डलाकारं व्याप्तं येन चराचरं गगनालिङ्गमाराध्यं त्वां सूर्यं प्रणमाम्यहं निर्मलं निर्विकल्पं च निर्विकारं निरामयं जगत्कर्ता जगद्धर्तास्त्वां सूर्यं प्रणमाम्यहं सूर्यस्तोत्रं जपेन्नित्यं ग्रहपीडाविनाशनं धनं धान्यं मनोवाञ्छा श्रियः प्राप्नोति नित्यशः शिवरात्रिसहस्रेषु कृत्वा जागरणं भवेत् यत्फलं लभते सर्वं तद्वै सूर्यस्य दर्शनात् 11 सहस्राणि सङ्क्रान्त्ययुतमेव च 7 कोटिषु दर्शेषु तत्फलं सूर्यदर्शनात् अश्वमेधसहस्राणि वाजपेयशतानि च कोटिकन्याप्रदानानि तत्फलं सूर्यदर्शनात् गयापिण्डः परं दाने पितॄणां च समुद्धरं दृष्ट्वा ह्यग्रेश्वरं देवं तत्फलं समवाप्नुयात् अग्नेश्वरसमोपेतो सोमनाथस्तथैव च केदारमुदकं पीत्वा पुनर्जन्म न विद्यते सूर्यस्तोत्रं पठेन्नित्यम् एकचित्तः समाहितः दुःखदारिद्र्यनिर्मुक्तः सूर्यलोकं स गच्छति
श्रीसूर्यदेवार्पणमस्तु। सप्ताश्वं समारुह्य अरुणसारथिमुत्तमं श्वेतपद्मधरं देवं त्वां सूर्यं प्रणमाम्यहं। बन्धूकपुष्पसङ्काशं हारकुण्डलभूषणम् एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहं। लोहितस्वर्णसङ्काशं सर्वलोकपितामहं सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहं। त्वं देव ईश्वरः शक्र ब्रह्म विष्णु महेश्वराट् परं धर्मं परं ज्ञानं त्वां सूर्यं प्रणमाम्यहं। त्वं देवलोककर्ता च कीर्त्यात्मा करणांशकं तेजो रुद्रधरं दैवं त्वां सूर्यं प्रणमाम्यहं। पृथिव्यत्तेजो वायुश्च आत्माप्याकाशमेव च सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं गगनालिङ्गमाराध्यं त्वां सूर्यं प्रणमाम्यहम्। निर्मलं निर्विकल्पं च निर्विकारं निरामयं जगत्कर्ता जगद्धर्तास्त्वां सूर्यं प्रणमाम्यहं। सूर्यस्तोत्रं जपे नित्यं ग्रहपीडाविनाशनं धनं धान्यं मनोवाञ्छा श्रियः प्राप्नोति नित्यशः। शिवरात्रिसहस्रेषु कृत्वा जागरणं भवेत् यत्फलं लभते सर्वं तद्वै सूर्यस्य दर्शनात्। एकादशी सहस्राणि सङ्क्रान्त्ययुतमेव च सप्तकोटिषु दर्शेषु तत्फलं सूर्यदर्शनात्। अश्वमेधसहस्राणि वाजपेयशतानि च कोटिकन्याप्रदानानि तत्फलं सूर्यदर्शनात्। गयापिण्डः परं दाने पितॄणां च समुद्धरं दृष्ट्वा ह्यग्रेश्वरं देवं तत्फलं समवाप्नुयात्। अग्नेश्वरसमोपेतो सोमनाथस्तथैव च केदारमुदकं पीत्वा पुनर्जन्म न विद्यते। सूर्यस्तोत्रं पठेन्नित्यं एकचित्तः समाहितः दुःखदारिद्र्यनिर्मुक्तः सूर्यलोकं स गच्छति। श्रीसूर्यदेवार्पणमस्तु। सप्ताश्वं समारुह्य अरुणसारथिमुत्तमं श्वेतपद्मधरं देवं त्वां सूर्यं प्रणमाम्यहं। बन्धूकपुष्पसङ्काशं हारकुण्डलभूषणम् एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहं। लोहितस्वर्णसङ्काशं सर्वलोकपितामहं सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहं। त्वं देव ईश्वरः शक्र ब्रह्म विष्णु महेश्वराट् परं धर्मं परं ज्ञानं त्वां सूर्यं प्रणमाम्यहं। त्वं देवलोककर्ता च कीर्त्यात्मा करणांशकं तेजो रुद्रधरं दैवं त्वां सूर्यं प्रणमाम्यहं।
पृथिव्यत्तेजो वायुश्च आत्माप्याकाशमेव च सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहम् अखण्डमण्डलाकारं व्याप्तं येन चराचरं गगनालिङ्गमाराध्यं त्वां सूर्यं प्रणमाम्यहम् निर्मलं निर्विकल्पं च निर्विकारं निरामयं जगत्कर्ता जगद्धर्तास्त्वां सूर्यं प्रणमाम्यहम् सूर्यस्तोत्रं जपे नित्यं ग्रहपीडाविनाशनं धनं धान्यं मनोवाञ्छा श्रियः प्राप्नोति नित्यशः शिवरात्रिसहस्रेषु कृत्वा जागरणं भवेत् यत्फलं लभते सर्वं तद्वै सूर्यस्य दर्शनात् एकादशी सहस्राणि सङ्क्रान्त्ययुतमेव च सप्तकोटिषु दर्शेषु तत्फलं सूर्यदर्शनात् अश्वमेधसहस्राणि वाजपेयशतानि च कोटिकन्याप्रदानानि तत्फलं सूर्यदर्शनात् गयापिण्डः परं दाने पितॄणां च समुद्धरं दृष्ट्वा ह्यग्रेश्वरं देवं तत्फलं समवाप्नुयात् अग्नेश्वरसमोपेतो सोमनाथस्तथैव च केदारमुदकं पीत्वा पुनर्जन्म न विद्यते सूर्यस्तोत्रं पठेन्नित्यम् एकचित्तः समाहितः दुःखदारिद्र्यनिर्मुक्तः सूर्यलोकं स गच्छति श्रीसूर्यदेवार्पणमस्तु सप्ताश्वं समारुह्य अरुणसारथिमुत्तमं श्वेतपद्मधरं देवं त्वां सूर्यं प्रणमाम्यहम् बन्धूकपुष्पसङ्काशं हारकुण्डलभूषणम् एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहम् लोहितस्वर्णसङ्काशं सर्वलोकपितामहं सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहम् त्वं देव ईश्वरः शक्र ब्रह्मविष्णुमहेश्वराट् परं धर्मं परं ज्ञानं त्वां सूर्यं प्रणमाम्यहम् त्वं देवलोककर्ता च कीर्त्यात्मा करणांशका तेजो रुद्रधरं दैवं त्वां सूर्यं प्रणमाम्यहम् पृथिव्यत्तेजो वायुश्च आत्माप्याकाशमेव च सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहम् अखण्डमण्डलाकारं व्याप्तं येन चराचरं गगनालिङ्गमाराध्यं त्वां सूर्यं प्रणमाम्यहम् निर्मलं निर्विकल्पं च निर्विकारं निरामयं जगत्कर्ता जगद्धर्तास्त्वां सूर्यं प्रणमाम्यहम् सूर्यस्तोत्रं जपे नित्यं ग्रहपीडाविनाशनं धनं धान्यं मनोवाञ्छा श्रियः प्राप्नोति नित्यशः शिवरात्रिसहस्रेषु कृत्वा जागरणं भवेत् यत्फलं लभते सर्वं तद्वै सूर्यस्य दर्शनात्
एकादशी सहस्राणि सङ्क्रान्त्ययुतमेव च सप्तकोटिषु दर्शेषु तत्फलं सूर्यदर्शनात् अश्वमेधसहस्राणि वाजपेयशतानि च कोटिकन्याप्रदानानि तत्फलं सूर्यदर्शनात् गयापिण्डः परं दाने पितॄणां च समुद्धरं दृष्ट्वा ह्यग्रेश्वरं देवं तत्फलं समवाप्नुयात् अग्नेश्वरसमोपेतो सोमनाथस्तथैव च केदारमुदकं पीत्वा पुनर्जन्म न विद्यते सूर्यस्तोत्रं पठेन्नित्यम् एकचित्तः समाहितः दुःखदारिद्र्यनिर्मुक्तः सूर्यलोकं स गच्छति। श्रीसूर्यदेवार्पणमस्तु।